प्रधानमंत्री नरेंद्र मोदी त्रयाणां देशानां यात्रायै अद्य प्रस्थास्यति। श्री मोदी फ्रांस, डेनमार्क, जर्मनी देशानां निज समकक्षैः साकं करिष्यति द्विपक्षीयां मन्त्रणाम्। भारत जर्मनी अन्तः सर्वकारीय परामर्शस्य षष्ठ संस्करणस्य सह अध्यक्षतामपि करिष्यतः उभौ नेतारौ। देशे कृष्णांगाराणां नास्ति काचित् अल्पता। केंद्रीय कृष्णांगार मंत्री उक्तवान् यत् कृष्णांगाराणां विवर्धमान याच्चायाः मध्ये नित्यमेव पर्याप्त मात्रायां कृष्णांगार ताप संयंत्रेभ्यः कृष्णांगाराः उपपाद्यन्ते। विपक्षी दलेषु कृतवान् प्रहारम्। विपक्षिणः तथ्यबोधं विनैव कुर्वन्ति भ्रम प्रचारम्। विश्वस्मिन् अपि विश्वे अद्य अन्ताराष्ट्रियः श्रमिक दिवसः परिपाल्यते। ऐषमः श्रमिक दिवसस्य विषयः सकारात्मक सुरक्षायै, स्वास्थ्य संस्कृतेः निर्माणाय च सम्भूय कार्याचरणम् अस्ति। रूसदेशेन यूक्रेन देशे सैन्याभियानं कृतं तीव्रम्। एकस्मिन् रूसदेशीय प्रक्षेप्यास्त्र प्रहारे ओडेसा नगरस्य मुख्य विमानपत्तने नवनिर्मित विमानोड्डयन पक्षपट्टिका कृता विनष्टा। राष्ट्रपति जेलेंस्की उक्तवान् यत् विमानोड्डयन पथपट्टिकायाः पुनः निर्माणे 10 वर्षाणां समयः लगिष्यति। क्रीडावार्तासु रियल मैड्रिड दलेन कीर्तिमत्तापूर्वकं 35 पर्याये अपि ला लीगा इत्येषा स्पर्धा विजिता। मैड्रिड दलेन एस्पेनयोल दलं 0-4 अंकैः पराजितम्। एमएस धोनी पुनः चेन्नई सुपर किंग्स दलस्य प्रमुखः जातः। रवींद्र जडेजा स्पर्धा श्रृंखलायाः मध्ये एव दलप्रमुखत्वं त्यक्तवान्। धोनी दलप्रमुखत्वेन अद्य सनराइजर्स हैदराबाद दलं विरुध्य स्पर्धाजिरे योत्स्यति। अपि च बेंगलुरु प्रवर्तमाने खेलो इंडिया यूनिवर्सिटी इत्यस्य स्पर्धासु दूती चन्दः 100 मीटर मितात्मक धावन स्पर्धायां स्वर्णपदकं विजितवती। पदकतालिकायां धाविकायाः जैन विश्वविद्यालयीय शीर्षस्थाने आधिपत्यं यथावस्थम्। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी मे मासस्य 2 दिनांकतः 4 दिनांकपर्यन्तं जर्मनी, डेनमार्क, फ्रांस देशानां यात्रां करिष्यति। एषा प्रधानमन्त्रिणः वर्षस्य प्रथमा यात्रा भविष्यति। यात्रायाः प्रथमे चरणे प्रधानमन्त्री जर्मनी देशस्य राजधान्यां बर्लिन नगर्यां जर्मनी देशस्य राष्ट्राध्यक्षेण ओलाफ सोल्ज इत्येतेन सह द्विपक्षीय मन्त्रणां करिष्यति। नेतृद्वयं षष्ठस्य भारत जर्मनी अन्तः सर्वकारीय विचार विमर्शोपवेशनस्य सहाध्यक्षतां करिष्यति। प्रधानमन्त्री यात्रायाः द्वितीये चरणे डेनमार्क देशस्य प्रधानमन्त्रिणः मेटे फ्रेडरिक्सेन इत्येतस्य निमन्त्रणे राजधान्याः कोपेनहेगन नगर्याः यात्रां करिष्यति। यात्रावधौ प्रधानमन्त्री द्वितीये भारत नॉर्डिक शिखर सम्मेलने सहभागं करिष्यति। प्रधानमन्त्री डेनमार्क देशे प्रवासी भारतीयान् अपि सम्बोधयिष्यति। यात्रायाः अन्तिमे चरणे प्रधानमन्त्री फ्रांस देशं गमिष्यति। प्रधानमन्त्री फ्रांस देशस्य राष्ट्रपतिना इमैनुअल मैक्रों इत्येतेन सह मन्त्रणाम् अपि करिष्यति। विश्वस्मिन् अपि विश्वे अद्य अन्ताराष्ट्रियः श्रमिक दिवसः परिपाल्यते। एषः दिवसः समाजे कर्मकराणां, श्रमिकानां च योगदानस्य स्मरणार्थं, देशस्य निर्माणे तेषाम् अतुलनीय योगदानस्य सम्मानार्थं च समायोज्यते। एषः दिवसः विश्वस्य कर्मकराणां, श्रमिकाणां च वर्गाय समर्पितः अस्ति। ऐषमः श्रमिक दिवसस्य विषयः सकारात्मक सुरक्षायै, स्वास्थ्य संस्कृतेः निर्माणाय च सम्भूय कार्याचरणम् अस्ति। अन्ताराष्ट्रिय श्रमिक दिवसस्य प्रारम्भः 1986 वर्षे मई मासस्य प्रथम दिनाङ्के अमेरिका देशे आयोजिते एकस्मिन् आन्दोलने जातः आसीत्। तत्रैव भारते श्रमिक दिवसस्य प्रारम्भः चेन्नय्यां 23-19 वर्षे प्रथमायां मे मासस्य प्रथम दिनाङ्के जातः आसीत्।
राष्ट्रे कोरोना संक्रमणं विरुध्य सूच्यौषधाभियानं तीव्रगत्या समेधते। स्वास्थ्य परिवार कल्याण मंत्रालयेन सूचितं यत् विगते अहोरात्रे 23 लाख जनेभ्यः सूच्यौषधानि प्रदत्तानि। 12 वर्ष वयोवर्गात् 14 वर्ष वयोवर्गीयेभ्यः 63 लक्षोत्तर 3 कोटि जनेभ्यः सूच्यौषधानि प्रदत्तानि। स्वास्थ्यकर्मिभ्यः अग्रिमपङ्क्तौ कार्यकर्तृभ्यः 18 वर्ष वयोवर्गात् अधिकेभ्यः जनेभ्यश्च सुरक्षोपायत्वेन 82 लक्षोत्तर 2 कोटितः अधिकानि सूच्यौषधानि प्रदत्तानि। केन्द्रीय स्वास्थ्य मंत्रिणा मनसुख मांडविया वर्येण उक्तं यत् 12 वर्ष वयोवर्गात् 14 वर्ष वयोवर्गीयेभ्यः 60% अधिकेभ्यः किशोरेभ्यः सूच्यौषधस्य प्रथममात्राः प्रदत्ताः। तेन ट्वीट माध्यमेन एतेभ्यः बालेभ्यः शुभकामनाः प्रदत्ताः। ध्यानास्पदं तथ्यमिदं यत् विगतमासस्य 16 दिनाङ्कतः एतस्मै वर्गाय सूच्यौषधीकरणाभियानम् आरब्धम्। तैलविपणन समवायाः अद्य उज्ज्वला दिवसस्य अवसरे 5,000 अधिकानां LPG इत्याख्यानं पञ्चायतानाम् आयोजनं करिष्यन्ति। अत्र जनाः LPG इति वात्याः सुरक्षित निरन्तरोपयोगस्य स्वानुभवान् प्रस्तोष्यन्ति। सममेव ग्राहकाणां संख्याः वर्धितुम् अपि प्रयासाः करिष्यन्ति। ध्यानास्पदं तथ्यमिदं यत् प्रधानमंत्री उज्ज्वला योजना 16-2000 वर्षे उत्तरप्रदेशस्य बलियायां प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रारब्धा आसीत्। एषा योजना निर्धनता रेखातः अधोवर्तमानेभ्यः परिवारेभ्यः महानसीय वातेः वितरणस्य दिशि महत्वपूर्णः पदक्षेपः अस्ति। प्रधानमंत्री नरेन्द्र मोदी नवदिल्ली स्थिते विज्ञान भवने समायोजिते एकस्मिन् सम्मेलने न्यायालयीय निर्णयेषु स्थानीय भाषायाः प्रयोगवर्धनार्थं समाह्वानं कृतवान्। अनेन न्यायिक व्यवस्थायां सर्वसाधारण जनानां विश्वासः वर्धिष्यति। नवदिल्ल्यां राज्याणां मुख्यमन्त्रिणां उच्च न्यायालयानां मुख्य न्यायाधीशानां च संयुक्त सम्मेलने प्रधानमंत्री मोदी उक्तवान् यत् एतस्याः संविधानिक संस्थाद्वय्याः सन्तुलनं देशे प्रभावितया समयबद्ध न्यायिक व्यवस्थायाः प्रारूपं सज्जीकरिष्यति। प्रधानमंत्री स्वाधीनतायाः 75 वर्ष पूर्त्यवसरे न्यायपालिकायाः कार्यपालिकायाः च भूमिकाम् उत्तरदायित्वं च स्पष्टीकृतवान्। श्री मोदी उक्तवान् यत् अमृतकालावसरे देशे एतादृशी न्यायिक व्यवस्था व्यवस्थापिता भवेत् यस्मिन् सर्वे अपि सारल्येन शीघ्रतया च न्यायं प्राप्नुं शक्नुयुः। अमृत काल में हमारा विजन एक ऐसी न्याय व्यवस्था का होना चाहिए जिसमें न्याय सुलभ हो, न्याय त्वरित हो और न्याय सबके लिए हो। साथियों, देश में न्याय की देरी को कम करने के लिए सरकार अपने स्तर से हर संभव प्रयास कर रही है। हम जुडिशियल स्ट्रेंथ को बढ़ाने के लिए प्रयास कर रहे हैं। जुडिशियल इंफ्रास्ट्रक्चर को बेहतर करने की कोशिश चल रही है। केस मैनेजमेंट के लिए आईसीटी के इस्तेमाल की शुरुआत भी की गई है। सबऑर्डिनेट कोर्ट्स और डिस्ट्रिक्ट कोर्ट से लेकर हाई कोर्ट तक वैकेंसीज को भरने के लिए भी प्रयास हो रहे हैं। अथ च प्रधानमंत्री उक्तवान् यत् सर्वकारः न्यायिक प्रणाल्यां प्रौद्योगिक्याः संभावनाः डिजिटल इंडिया इत्याख्यस्य अभियानस्य एकम् अनिवार्यम् अंगम् अस्ति। आज पूरी दुनिया में नागरिकों के अधिकार के लिए, उनके सशक्तिकरण के लिए टेक्नोलॉजी एक इंपॉर्टेंट टूल बन चुकी है। हमारे जुडिशियल सिस्टम में भी टेक्नोलॉजी की संभावनाओं से आप सब परिचित हैं। हमारे ऑनरेबल जजेस समय समय पर इस विषय विमर्श को आगे भी बढ़ाते रहे हैं। भारत सरकार भी जुडिशियल सिस्टम में टेक्नोलॉजी की संभावनाओं को डिजिटल इंडिया मिशन का एक जरूरी हिस्सा मानती है। उदाहरण के तौर पर ई कोर्ट्स प्रोजेक्ट को आज मिशन मोड में इंप्लीमेंट किया जा रहा है। सुप्रीम कोर्ट ई कमेटी के मार्गदर्शन में जुडिशियल सिस्टम में टेक्नोलॉजी इंटीग्रेशन और डिजिटाइजेशन का काम तेजी से आगे बढ़ रहा है। अत्रावसरे प्रधान न्यायाधीशः NV रमणः उक्तवान्
यत् जनानाम् आवश्यकताः आकांक्षाः च ध्यात्वा व्यापकचर्चा विचारविमर्शपूर्वकं विधिनियमाः रचनीयाः सन्ति। National Judicial Infrastructure Authority of India, along with complementary state bodies, be created as a special purpose vehicle that will act as a chief coordinator as well as driving force for augmentation, creation of judicial infrastructure as per the proposal sent by the Honorable Chief Justice of India to the Union Government. दिल्ल्यां शनिवासरे 20,500 नूतन कोरोना प्रकरणानि समक्षम् आगतानि। सहैव एकः जनः संक्रमणात् मृत्युं सम्प्राप्तः। दिल्ल्याः स्वास्थ्य विभागेन सूचितं यत् राज्ये कोरोनायाः संक्रमणमितिः प्रतिशतं 0.10% वर्तते। साम्प्रतं यावत् दिल्ल्याम् आहत्य 75,63,000 कोरोना प्रकरणानि अभवन्। सममेव मृतकानां संख्या आहत्य 75,126,000 संजाता। महाराष्ट्रे यह कोरोना संक्रमणस्य 55,100 नूतनानि प्रकरणानि सम्मुखम् आयातानि। संक्रमणतः एकस्य जनस्य मृत्युः जातः अस्ति। राज्ये कोरोनायाः कारणेन अधुना यावत् 32,777,770,870 प्रकरणानि समागतानि सन्ति। मृतकानां संख्या च 43,800,774,100 जाता अस्ति। राज्ये स्वास्थ्य विभागस्य अनुसारेण महाराष्ट्रे सम्प्रति कोरोनायाः 98,900 सक्रियाणि प्रकरणानि उपचाराधीनानि सन्ति। राज्ये कोरोनायाः एकः एव मृत्युः मुम्बय्यां जातः अस्ति। महाराष्ट्रे संक्रमणतः स्वस्थीभूयमानानां परिमितिः प्रतिशतं 0.1198 अस्ति। तत्रैव संक्रमणतः मृत्युपरिमितिः प्रतिशतं 8.1 वर्तते। रूसदेशेन यूक्रेन देशे सैन्याभियानं कृतं तीव्रम्। एकस्मिन् रूसदेशीय प्रक्षेप्यास्त्र प्रहारे ओडेसा नगरस्य मुख्य विमानपत्तने नवनिर्मित विमानोड्डयन पथपट्टिका कृता विनष्टा। राष्ट्रपति जेलेंस्की उक्तवान् यत् विमानोड्डयन पथपट्टिकायाः पुनः निर्माणे 10 वर्षाणां समयः लगिष्यति। रियल मैड्रिड दलेन कीर्तिमत्तापूर्वकं 35 पर्याये अपि ला लीगा इत्येषा स्पर्धा विजिता। मैड्रिड दलेन एस्पेनियोल दलं 0 विरुध्य 4 अंकैः पराजितम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।